कर्तव्याचार्थ सारेपि काव्ये शब्द विचित्रता विना घंटा टणत्कारं गजो गच्छन्न शोभते। साम्प्रतिके विपरीत कालेपि संस्कृत पदक्रम रूपं वार्तावली निनादं पुरस्कर्तुं समागता पुनरपि यमहं सत्यप्रिया प्रणमामि संस्कृतानुराग प्रवर्धकान् सकलान् जनान्। नव कोरोना विषाणु संक्रमिते काले इतो निष्क्रांतान् दुराक्रांतान् आक्रांतांश्च जनान् सर्वान् शब्द वैचित्र्यौषधमात्रेण संस्तौमि अयमहमपि नारायण दत्तः। नारायण दत्त नमने दत्तचित्ताः वयं कथं न परस्परं नुमः। सत्यं प्रियं च उद्भावितं भवत्या स्वनामानुसारेण भवतु नुमस्तं नमस्ते च। किमुक्तं नुमस्तं किमिदं नुमस्तं? वयं नुमस्तं अर्थात दर्शकं दूरदर्शन प्रतिदर्शकम् इति। परं दर्शकमेव कथं न वयं नुमस्तां त दर्शिकामिति। दर्शिका च दर्शकश्च इति एकशेषायतेन ततोऽनुदर्शकपदं भवतु। प्रतिदर्शकं सम्मानयामो वयं तर्हि दर्शनीया दर्शिका दर्शिकाः वा अस्मन्नमनाञ्जलितः कथं शक्ताः दूरी भवितुम्। एवं दर्शिकाः दर्शकाश्च शृणुमः वयं पुनरपि अस्मदीय सुभाषितमुखेन दर्शिकानाम् अपि तु कन्यानां महिलानां माहात्म्यम्। 10 पुत्र समा कन्या 10 पुत्रान् प्रवर्धयन् यत्फलं लभते मर्त्यस्तल्लभ्यं कन्ययैकया। एक पुत्री 10 पुत्रों के समान है। कोई व्यक्ति 10 पुत्रों के लालन पालन से जो फल प्राप्त करता है, वही फल केवल एक कन्या के पालन पोषण से प्राप्त हो जाता है। One daughter is equivalent to 10 sons. By raising a single daughter, a person reaps the same good fortune as one gets by raising 10 sons. साध्वी अस्मदीया सुभाषितावली अनयैव अभेदात्मिकीं प्रज्ञा पूर्णिमा प्रकृतिं प्राप्तुं प्रापयितुं वा पारयामो वयम् इत्यस्मत् साफल्यमपि कथञ्चन। परम एतत् प्रभाव प्रवाहात् पश्चात् वयं कोरोना कालिकं दुष्प्रभावकम् अथ सुप्रभावकमपि तद् यथा प्रधानमंत्री विहितं बुद्ध पूर्णिमा संदेशादिकम् एतत् साप्ताहिकं प्रमुखास्पदं वृत्तमात्रं प्रसारयितुं सिद्धाः स्मः प्रवाहि वार्ताभिः। विदेशेषु कोरोना संक्रमण स्थितेः बद्धानां भारतीयानां स्वदेशं प्रति समानयनाय कटिबद्धेन भारतीय प्रशासनेन आरब्धं वंदे भारत अर्थात वंदे भारतम् इत्याख्यम् अभियानं सिंगापुरतः 34,102 संख्याकाः, ढाकातः 65,100 संख्याकाः, बहरीनतः 82,100 संख्याकाः भारतीयाः प्रत्यावर्तिताः। अथ दुबईतः चेन्नईनगरं सम्प्राप्तेन विमानेन 55,103 संख्याकानां भारतीयानां प्रत्यानयनं सम्भूतम्। विदेशेभ्यो भारतीयान् प्रत्यावर्तयितुं नौसैन्यबलस्यापि भृशं साहाय्यम् उररीक्रियते। समुद्रसेतुरूपाभियानस्य प्रथमे चरणे INS जलाश्वद्वारा मालदीवतः कोच्चि नगरं प्रत्यागन्तुं सिद्धाः 98,600 संख्याकाः भारतीयाः। रविवासरे स्युः एते सम्प्राप्ताः भारतम्। अग्रिमे सप्ताहेपि जलाश्वद्वारा समुद्धारकार्यं प्रवर्तयिष्यते। आगमनिर्गमरोधावधौ राज्यान्तरेषु बद्धान् श्रमिकान् प्रवासिजनांश्च तत्तद् राज्यं सम्प्रापयितुं विशिष्ट रेलयान परिचालनम् अनवरतमस्ति जायमानम्। अनेन लक्षाधिकाः श्रमिकाः प्रवासिनश्च स्वस्वराज्यं सम्प्रापिताः। रेलयान परिचालन स्थानीय प्रशासनाभ्यां कोरोना विषाणु संक्रमण विरोधिनः दिशानिर्देशाः पूर्णतः सन्ति अवधीयमानाः। प्रधानमन्त्रिणा नरेन्द्र मोदिना दृश्यश्रव्यतन्त्रीयो वैशाख बुद्ध पूर्णिमा दिवसावसरीयः समारोहः सम्बोधितः। अत्रावसरे तेन भगवतो बुद्धस्य सन्देशानां माहात्म्यं विशेषतः प्रकटीकृतम्। प्रधानमन्त्रिणा वैश्विके कोरोना संक्रमण संकटक्रमे अहर्निशं मानवसेवायां तत्परेभ्यः योद्धृभ्यः स्वीयं नमः ख्यापितम्। तेनेदमप्युक्तं यत् भारतं यथेतिहासं देशान्तराणां सहायतार्थमस्ति सर्वथा सन्नद्धम्।
अधिभारतं कोरोना विषाणु संक्रमण कारणात् सक्रिय रोगिणां संख्या प्रवर्ध्य प्रायः 38,000-मानमस्ति संस्पृशन्ति। 39,516 संख्याकाः पूर्णतः आप्तवन्तः स्वास्थ्यं, परन्तु 86,000 संख्याकाः कालग्रासीभूताः। स्वास्थ्यमन्त्रिणा राज्यमन्त्रिभिः सह सम्मिल्य तमिलनाडु, तेलंगाना, कर्णाटक प्रदेशानां स्वास्थ्यमन्त्रिणां परामर्शादिकम् अपि संगृहीतम्। सम्पूर्णेऽपि विश्वे 39 लक्ष संख्याकाः जनाः कोरोना संक्रमणेन सन्ति आक्रान्ताः। अनेन विषाणुना तावत् अधिविश्वं प्रायः 15,00,000 संख्याकानां मृत्योः अपि स्पष्टा सूचना प्रकट्यते इति भीषणं तथ्यमेकम्। यद्यपि 13 लक्ष संख्याकैः विषाणुदुष्प्रभावः पराजितोऽपि इत्ययं तावत् सुखास्पदं तथ्यम्। विशाखापत्तनमस्थं निकषा वेङ्कटपुरम् इत्याख्ये ग्रामे LPG पॉलिमर निर्माणागारे स्टायरीन् इत्याख्यवाते निस्सरणकारणात् 11 संख्याकाः मृताः, नैके च सन्ति गम्भीरस्थित्यां। राष्ट्रियापत्प्रतीकारबलप्रदत्तेन सहयोगेन स्थितिः ततः नियन्त्रिता। प्रधानमन्त्रिणा तावत् दिल्ल्यां राष्ट्रियापत्प्रतीकारबलस्य अधिकारिभिः सह एतत् दुर्घटनाविषयमाधृत्य विमृष्टम्। महाराष्ट्रस्य औरंगाबादनगरे भारवाही रेलयानपरिचालनक्रमे समागतपथानां 16 संख्याकानां श्रमिकाणां शोकास्पदं मृत्युदुर्घटना दुर्वृत्ता। दुर्घटनामाधृत्य अन्वीक्षणादेशोऽस्ति प्रदत्तः। मृतकेभ्यः सहायता राशिप्रदानार्थमपि वर्तते समुद्घुष्टम्। प्रधानमन्त्रिणा घटनामालक्ष्य तावत् प्रकटितः स्वीयः शोकः। रक्षामन्त्रिणा राजनाथसिंहेन उत्तराखण्डे कैलासमानसरोवर यात्रायै नवनिर्मितस्य मार्गस्य दृश्यश्रव्यतन्त्रीय समुपवेशनमाध्यमेन विहितं समुद्घाटनम्। साम्प्रतम् एतत् मार्गप्रयोगद्वारा 5 दिनापेक्षया दिनद्वये एव सम्पादयिष्यते मानसरोवर यात्रा। केन्द्रीय माध्यमिक शिक्षा मंडलेन 10वीं कक्षायाः 12वीं कक्षायाश्चापि अवशेषायितानां परीक्षाणां विनिर्धारितदिनाङ्काः सन्ति समुद्घुष्टाः। परीक्षाः इमाः जुलै मासस्य प्रथमदिनाङ्कतः आरभ्य 15 दिनाङ्कं यावत् सम्पादयिष्यन्ते। केन्द्रीय मानव संसाधन विकास मन्त्रिणा डॉ रमेश पोखरियाल निशंकेन सुविस्तृत सूचना यथाशीघ्रं प्रदास्यते। प्रियाः प्रेक्षणप्रियाः, जानन्त्येव भवन्तः यत् लॉकडाउन इत्येतद्द्वारा वयं सर्वेपि अनुभूयमानाः प्रायः पुनरपि बद्धीकृताः इव। आम्, समग्रे एव संसारे कोरोनाक्रान्ताः जनाः कुत्रचित् सन्ति पूर्णतो बद्धाः, क्वचित् च किञ्चित् शैथिल्यम् अवाप्य अपि कथञ्चित् अबद्धाः इति तथ्यं। यतः सत्यप्रिये लॉकडाउन इति वैदेशिकशब्दस्तु प्रतिराष्ट्रं तदर्थपरिपालनदिशा विविधायते। अत एव स्वस्थभारतेऽपि कोरोना व्युत्पादितेन सङ्कटवैविध्याधारेण पिधानापेक्षया प्राधान्येन आगमनिर्गमरोधस्वरूपमेव सम्मुखं विद्यते। प्राधान्येन हि व्यपदेशाः भवन्ति, तदप्यर्थदिशैव इत्यपि सुवचम्। तर्हि भारते विशेषतः इममेव आगमनिर्गमरोधार्थकम् आक्रान्तता विनिवेदकं कोरोना दुष्प्रभावं निरूपयामः वयम् एतद् विवरणक्रमेण। कोरोना महामारी विरोधिनी संघर्षे पुरोधसां भूमिकां विदधानाः चिकित्सकाः, स्वच्छता कार्मिकाः, सहायिनः इतरे च जनाः सेनाभिः विस्मयावह रीत्या अभिवादिताः। कोरोना संघर्षकान् बहुमानयितुं फ्लाई पास्ट इत्याख्या वैमानिकी मानवन्दना आयोजिता। श्रीनगरतः त्रिवेन्द्रं पर्यन्तं, डिब्रूगढ़तः कच्छप पर्यन्तं च कोविड-19 महारोगस्य उपचर्यारतेषु रुग्णालयेषु पुष्पवृष्टिः विधाय मानाभिवादनं विहितम्। वायुसैन्येन स्वपद्धत्या कोरोना संघर्षकान् अभिवाद्य तेषाम् उत्साहोऽभिवर्धितः। भारतीय वायुसेनायाः उदग्र विमानेन कोरोना रुग्णान् उपचार्यमाणानां रुग्णालयानाम् उपरिष्टात् उड्डयनं विधाय कोरोना संघर्षकान् सम्मानयितुं पुष्पवर्षाः विहिताः। नानाभागेषु वैमानिकमानवन्दनां विधाय सैन्यवाद्यवृन्दद्वारा च सङ्गीतसमायोजनपूर्वकं तेभ्यः साधुवादाः अभिव्यञ्जिताः। कोरोना विरोधि समरे अहर्निशं कार्यव्यापृतान् आरक्षि कार्मिकान् प्रति कृतज्ञता ज्ञापनाय दिल्ल्याम् आरक्षिबलीये स्मारकस्थले सुमन वृष्टिं विधाय आरक्षि कार्मिकाः अभिवादिताः।
शहीदों को सम्मान देगा। सेनात्रयस्य अध्यक्षाणां प्रतिनिधिभिः आरक्षि स्मारके पुष्पाञ्जलयः समर्पिताः। राजपथे कोरोना योद्धॄणाम् उत्साहवर्धनाय भारतीय वायुसेनया वैमानिकाभिवादन पूर्वकं पुष्पवृष्टिर्विहिता। अभिवादन प्रक्रमेऽस्मिन् सुखोई 30 MKI, मिग 39 जगुआर विमानानि समाहितानि आसन्। कोविड-19 ग्रस्तानां रोगिणाम् उपचारकरेषु रुग्णालयेषु पाटलपुष्पपल्लवानां वृष्टिः समेत्य नौसैन्यस्य पोतेषु दीपप्रज्वालनं विधाय सशस्त्रबलैः सैन्यभावेन कोरोना संघर्षकाः अभिवाद्यन्ते। भारतीय वायुसैन्येन श्रीनगरे डलसरोवरम् उपरि वैमानिक सञ्चलन पुरस्सरं चिकित्सकाकर्मिसहिताः सकलाः कोरोना योद्धारः मानवन्दनया अभिनन्दिताः। देशस्य तटसीमा क्षेत्रेषु जलसैन्येन कोरोना योद्धारः विशिष्टपद्धत्या सम्मानिताः। जलसैन्यस्य युद्धपोतेषु दीपोद्दीपनं विधाय एषां प्रति कार्तज्ञम् अभिव्यञ्जितम्। केरल, तमिलनाडु, महाराष्ट्राणां तटसीमासु जलसेनायाः युद्धपोतेषु अग्निक्रीडनकैः सममेव दीपप्रज्वालनद्वारा कोरोना योद्धॄन् प्रति साधुवादाः ज्ञापिताः। वार्तावलीवृत्तं डीडी न्यूज़। आगमनिर्गमरोधावधिः पुनरपि प्रवर्धितः इति दृढं सम्यक् इति ज्ञात्वापि न रोचते मे पुनरावर्तनमिदम्। पुनरावर्तनं तु तदेव अभिलष्येत सर्वैः यत् वस्तुतः प्रियता प्रतिपादकम् अनुभूयते। स्मरति भवान् यत् कार्यक्रमादौ सुभाषितमपि पुनरावर्तितमेव अस्माभिः इति? सत्यमेतत्। परिवर्तनं तावत् न रोचेत यस्मैचित् कस्मैचिदपि, परं पुनरावर्तनं तु पश्यतु, इतिहासोऽपि बहुधा पुनरावर्तयति आत्मानं। मह्यं तु एतदर्थमेव रोचते इदं कालिकं पुनरावर्तननर्तनं। भवतु पुनरावर्तननर्तनसमाराधक। वस्तुतः कोरोना दुष्प्रभाविते काले वयमपि पुनरावर्त्य साक्षात्कारक्रमप्रदर्शनाय विवशायिताः इव एव। आम्, दर्शकाः अपि जानीयुः तावत् पुनरावर्तनविवशतायामपि संस्कृतसम्भाषकसमवाये अन्यतमां स्वीडन् देशीयाम् आनन्दस्वरसारिणीम् आनन्दाहिमानीं संश्रुत्य किं वा अस्माकं पूर्वतनप्रसिद्धसाक्षात्कारेषु एकतमं संवादं विश्रुत्य प्रवर्धयन्तु भवन्तः वैदेशिकमुखनिःसृतं संस्कृतशब्दश्रवणानन्दम्। आनंदा हिमानी एका स्वीडन देशीया महिला या हि बाल्यावस्थायां दृष्टस्वप्नानन्तरम् आध्यात्मं प्रति आकृष्टा अभवत्। आध्यात्मसाधिकया अनया योगप्राणायामोपासनादिभिः संस्कृतप्रचारः क्रियते। स्वीडिश चिकित्सालये चिकित्सकसहायिकारूपेण वृत्तिं कुर्वत्या आनंदा हिमानी महोदयया भारतीय ज्ञानपरम्परा सम्बद्धाः नैके कार्यक्रमाः स्वीडन चिकित्सकसहायिकाभ्यः समायोजिताः। आध्यात्माकृष्टा एषा भारतमागत्य साधनाभ्यासं कृतवती। ततश्च 6 मासाः संस्कृतसम्भाषणं पठितुम् अनया यापिताः। अधुना आनंदा हिमानी महोदया संस्कृतसम्भाषणे कृतश्रमा इव संस्कृतं सम्भाषते।
महोदये, भवत्याः स्वागतं करोमि। नमस्कारः। सर्वप्रथमं प्रष्टुमिच्छामि, स्वीडन् देशीया भवति, तत्र सर्वप्रथमं भारतविषये अथ च संस्कृतविषये भवती कदा श्रुतवती? बाल्यकालतः मम सङ्गीते बहु रुचिः आसीत्। तदनन्तरं विद्यालये अपि सङ्गीतं पठितवती, पश्चिमस्य शास्त्रीयसङ्गीतम् इति। तस्मिन् समये एकया महिलया सह सम्पर्कम् अभवत्। सा माम् एकं ध्यानशिबिरम् आनीतवती। तत्र जीवने प्रथमवारम् एतादृशाः जनाः दृष्टवती ये शान्तिरूपेण उपवेश्य ओंकारस्य उच्चारणं कुर्वन्ति। अतः प्रथमं शब्दं यत् श्रुतवती संस्कृतेन तत् ओंकारनादम् आसीत्। तत्र स्वीडन् देशे तु संस्कृतपठनव्यवस्था तथा नास्ति, संस्कृतपरिवेशः नास्ति। संस्कृतपठने, संस्कृताध्ययने तत्र समस्याः आगताः स्युः, आचार्याः तत्र न स्युः प्रायः। तत्र भवती कथं कार्यं कृतवती, कथम् अध्ययनं कृतवती? ओंकारनादं श्रुत्वा मम जीवने बहूनि परिवर्तनानि आगतानि। यथा अधिकम् आनन्दिता आसं, दुःखेषु अपि शान्तिम् अनुभवितुं शक्नोमि। अतः मन्त्रेषु, श्लोकेषु मम विश्वासः अभवत्। संस्कृतं पठनीयम् इति इच्छा आसीत्। अतः भारतम् एव गन्तव्यम् आसीत्। यथा तत्र आचार्याः न सन्ति। मम आयुः 29 आसीत् यदा गङ्गोत्रीक्षेत्रं गतवती अध्ययनार्थं। तत्र कोऽपि उक्तवान्, संस्कृतभारती एकं संस्थानं वर्तते, ते सम्भाषणं पाठयन्ति। अतः बेङ्गलूरुं गतवती। तत्र 6 मासपर्यन्तं संस्कृतशिक्षां प्राप्तवती। यथा भवती उक्तवती अध्यात्मविषये भवत्याः रुचिः वर्तते, तर्हि अध्यात्मविषयाः अध्येतुं, श्लोकानां वा अध्ययनार्थं भवती संस्कृतभाषामेव किमर्थं चितवती? सत्यम्, अनुवादाः बहवः सन्ति ये अनुवादं कुर्वन्ति, PhD स्कालर्स् अपि सन्ति। परन्तु यदि आध्यात्मिकक्षेत्रे तेषाम् अनुभूतिः नास्ति तर्हि केवल स्पेक्युलेशन्स् भवति तेषां। यथा उपनिषदः प्रायः स्यात् एवं वदति अथवा एवं वदति, परन्तु यस्य आध्यात्मिकक्षेत्रे अनुभूतिः वर्तते, अहम् आत्मा अस्मि इति, सः ग्रन्थानाम् अर्थः सम्यक् रूपेण अवगन्तुं शक्नोति। अतः अनुवादाः समीचीनाः सन्ति, परन्तु तथापि संस्कृतभाषाया पठितुम् इष्टवती। संस्कृतभाषा यदि उच्चारणं कुर्मः तदा तस्य दिव्यकम्पनं वर्तते, अस्माकं शुद्धीकरणं भवति, वातावरणस्य शुद्धीकरणम् अपि भवति। भवती तत्र स्वीडन् देशे एकस्मिन् चिकित्सालये धात्रीरूपेण अपि कार्यं करोति। तत् कर्मणि संस्कृतस्य, भारतीयपरम्पराणां वा कश्चन योगदानः विद्यते? निश्चयेन महोदय। यथा तत्र ये मेडिकल स्टाफ सन्ति ते परस्परं लेक्चर्स्, सेमिनार्स् इत्यादि दास्यन्ति। दे वाण्ट् टु बी अपडेटेड्। तदा मम प्रयत्नं वर्तते यत् तत्र संस्कृतं योजयामि मध्ये मध्ये। यथा संस्कृतभाषा केवलं भाषा न, जीवनशैली अपि वर्तते, चिन्तनं, व्यवहारः च। अतः we can see that the most majority of the diseases are due to stress. We can see a lot of modern scientific studies which are made where they put electrodes on the head. They measure that people who talk Sanskrit or practice meditation, positive thinking, they have a greater release of dopamine and hormones like endorphin, adrenaline, which makes us more happy and content in life. तो तत्र चिकित्सालये भवती याः अन्याः तत्र धात्र्यः भवन्ति तासां कृतेपि संस्कृतश्लोकानां पारायणं कारयति? सत्यं, ते उक्तवन्तः अपि यत् अधिकं शान्तिम् अनुभवामः, आनन्दम् अनुभवामः। बहु समीचीनं। भवती शास्त्रीयं सङ्गीतमपि पठितवती। कृपया एकं स्वकीयं प्रियं पद्यं श्रावयतु।
एकं सूर्यमण्डलं स्तोत्रं वर्तते। नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने सहस्रसङ्ख्यायुगधारिणे नमः। शोभनः संस्कृतसम्प्रसारसक्षमः संवादः। स्वस्य कृते तु जीवन्ति प्रायशः सर्वे, परं संस्कृतसम्प्रसारस्य कृते जीवनयापनं तु नूनम् अद्भुतम्। प्रभाषितं पुनरपि सत्यं भवत्या। यद्यपि प्रभासितं भवति यत्किमपि बहुषु विषयेषु अस्माभिः यत् अयम् इयम् असौ वा स्वार्थाय न जीवति अपि तु परमार्थाय, तथापि तथ्यं तु ईदृशं भिद्यते प्रतिपदं वयं परीक्षामारभामहे चेत्। अहो परीक्षितं न वा अस्मद्गीतानुवाद निर्णायकैः यत् अपने लिए जिए तो क्या जिए एतस्य हिंदी गीतस्य समुचितम् अनुवादं विधाय स्वकृते संस्कृतकृते वा केन यशः समर्जितम् इति सर्वथोपयुक्ते काले स्मारयति भवति। अस्तु, विनिर्णायकैरस्माभिस्तु विना विवादम् अनुवादकान्तरान् पुनरपि पृष्ठीकृत्य न स्वकृते एव यशः समर्जकः अपि तु परमार्थतः संस्कृतसमर्चकः डॉक्टर हरेकृष्ण मेहरवर्यः अस्ति चेतः गीतानुवादस्पर्धा विजेतृरूपेण। साधुवादार्हाः मेहरवर्याः गानकर्मनिपुणः श्रीरङ्गभावेरपि स्वराङ्कनार्थं भृशम् अभिनन्द्यते अस्माभिः। स्वार्थपरे संसारेयं मनुजस्य वै सुपरिचया यो परस्मिन् पावके ज्वलितोऽस्ति एष हि मानवः। स्वकृते जीवेत् किं तर्हि जीवनं स्वकृते जीवेत् किं तर्हि जीवनं जीवेहेरिहृत् संसारकृते त्वं स्वकृते जीवेत् किं तर्हि जीवनम्। पण्याजिराज्जनानां वै किञ्चित् वयं न क्रेष्यामः पण्याजिराज्जनानां वै किञ्चित् वयं न क्रेष्यामः आविक्रिय स्वमानन्दं क्लेशं लोकस्य क्रेष्यामः क्षीणदीपानां ज्वालननिमित्तं क्षीणदीपानां ज्वालननिमित्तं जीवेहेरिहृत् संसारकृते त्वं स्वकृते जीवेत् किं तर्हि जीवनम्। मानञ्जनो यो वेत्ति स्वकं परमेश्वरं स विज्ञाता मानञ्जनो यो वेत्ति स्वकं परमेश्वरं स विज्ञाता स्वाधीन स्वभाव एव नरः रीति
कथन्नुदास्य गता शिरो न भवेत् विधातुं विनतं शिरो न भवेत् विधातुं विनतं जीवेः रेरुत् संसारकृते त्वं स्वकृते जीवेत् किन्तर्हि जीवनम्। सुमधुरस्वर समलंकृता तस्मात् गीतात् परं साम्प्रतमस्ति समयः नूतन स्पर्धा गीत समुद्घोषस्य। प्रिय दर्शकाः, भवदर्थं संस्कृत सम्प्रसारमुद्दिश्य अनुवादार्थं च नूतन स्पर्धा गीतमस्ति चिदमस्माभिः इदम्। उसको नहीं देखा हमने कभी पर इसकी जरूरत क्या होगी ऐ माँ तेरी सूरत से अलग भगवान की सूरत क्या होगी उसको नहीं देखा हमने कभी। एतस्य प्रचालित गीतस्य अनुवादं यथा शक्यं स्वयं संशोध्य प्रेषयन्तु भवन्तः अस्मदर्थं पट्टिकायां प्रदर्श्यमाने विनिर्धारित दिनाङ्कान्तराले। ततश्च गीतानुवाद स्पर्धायाः विजेता पुनरपि कः स्यात् इति ज्ञास्यन्ति भवन्तः इतो द्वितीये सप्ताहान्ते। साम्प्रतं वयं प्रदत्तार्धहोरावधिं प्रायशः पूर्णयामः, परम् अर्धेनापि संयोज्य संस्कृतसमैक्यं प्रसारयितु कामाः वयं सामाजिकदौर्यं परिपालयन्तः डीडी न्यूज़ इत्यतः दूरात् संस्कृतं प्रसारयन्तः सामाजिकसञ्जालसौविध्य वैशिष्ट्यं चापि प्रख्यापयन्तः समेभ्यः समाभ्योऽपि मङ्गलाभीप्सुभ्यः प्रभूतम् अतुल्यमाङ्गल्यमाविष्कुर्मः भव्य भविष्यार्थं भुवने इह तावत् सादरं सस्नेहमपि भवते च ते नमः। साहसमुदात्तमस्ति निजं प्रस्तरनिभाश्च प्राणानः साहसमुदात्तमस्ति निजं प्रस्तरनिभाश्च प्राणानः पदयोस्तले भुवं किं वा आकाशमेव न्यस्यामः पतितानां वै उत्थाननिमित्तं पतितानां वै उत्थाननिमित्तं जीवेः रेरुत् संसारकृते त्वं स्वकृते जीवेत् किन्तर्हि जीवनं स्वकृते जीवेत् किन्तर्हि जीवनं जीवेः रेरुत् संसारकृते त्वं स्वकृते जीवेत् किन्तर्हि जीवनम्।